अतः द्वितीयोऽध्यायः। हरिः ॐ। सहस्रशीर्षपुरुषः सहस्राक्षः सहस्रपातः भूमिगुं सर्वतः स्पृत्वा त्यतिष्ठदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वस्येषा नो जदन्नेनातिरोहति एतावानस्य महिमातोज्यायाश्च पुरुषः पादोश विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्व उदयति पुरुषः पादोषेह भवत् पुनः ततो विक्वं व्यक्रामत्शासनानशने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिचत वर्षाद भूमिमतो पुरः तस्मादज्ञा सर्वहुतः सम्भृतं मृगदाज्यं वसुंस्ताश्चक्रे वायव्या नारण्याय ग्राम्याश्च जे तस्मादज्ञा सर्वहुतः ऋचः सामानिजगिरे छन्दा गुंक्षिजगिरे तस्मादुश्चस्मादजायत तस्मादस्वा अजायन्त जे केचोभयादतः गावो हजगिरे तस्माद्जाता अजावयः तञ्जज्ञं बर्हि किं प्रोक्षन् भुरुगञ्जातमग्रतः तेन देवा अयजन्त साध्यारिगयश्च जे जत्पुरुकं जदधू कतिधाव्यकल्पयन् मुखं किमिषासीत् किं बाहु किमुरूपादाौ चेत्ते ब्राह्मणोऽस्य मुखमासीद्बाहुराजन्यः कृतः उरुतदश जे द्वेष्यः पद्भ्यां गुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुषो सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंशिष्णोर्ध्योः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रा तथा लोका कल्पयन् जतपुरुषेण हविका देवा जयन्मतन्वत वसन्तोषासीदाज्यं कृक्मैद्मः शरदविः सप्ताशासन् परिधय स्त्रिः सप्तसमिधं कृताः देवा जयन्त्यन्दन्वाना अबध्नन् पुरुषं वसुम् जज्ञेन जज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्नातेह नाकं महिमानः सचन्द्रजयत्र पूर्वे साध्यः सन्ति देवाः अद्भ्यः सम्भृतः पृथिवेरसा च विश्वकर्मणः समवर्तताग्रे तश त्वष्टा विदधद्रूपमेति धर्मतश देवत्वं माजामग्ने वेदाहमेतं पुरुषं महान्तमादित्यवर्णतमसः परस्तात् तमेव विदित्वातिमृत्युमेति नान्यः बन्धा विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते दशजोनिं परिपश्यन्ति धीरास्तस्मिन् हेतैस्त्रिभुवनानि विश्वाः जो देवेभ्ययात पतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो न मुरुचाय ब्राह्मये रुचं ब्रह्मा जनयन्तो देवाग्रतद्ब्रुवन् यशस्त्वैवं ब्राह्मणो विद्यात च देवा सन्वसे श्रेष्ठते लक्ष्मीसपत्न्यावहोरात्रे पार्श्वे नक्षत्राणि रूपमस्विनौ व्यातं नन्निगाणां मुमोयिगाणा सर्वलोकं मयिखाणः।